पठामि संस्कृतं नित्यं वदामि संस्कृत निवेदिता भगिनी अत्र रमेश रामन् इति नाम्ना अहमेव अस्तु पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि वन्दे वृन्दावनचरं वल्लवी जनवल्लभं जयन्ती सम्भवं धाम वैजयन्ती विभूषणम् कौसल्या भगिन्याः ध्वनिः विच्छिन्नः आसीत् सर्वैः श्रोतुं शक्यमासीत् वा सम्यक् इदानीं श्रूयते वा आं भगिनि इदानीं तु श्रोतुं शक्यते सौम्या भगिनी वाइस् न श्रूयते एवं पुनः अहं वदिष्यामि वा भगिनि नो चेत् इदानीमपि तादृशमस्ति वा चिन्ता नास्ति भगिनि श्रोतुं शक्यमासीत् किञ्चित् विच्छित्तिः अस्तु आरम्भं कुर्मः नमः सर्वेभ्यः यादवाभ्युदयः इत्यस्मिन् महाकाव्ये प्रथमसर्गे स्वामी वेदांत देशिक विरचित यादवाभ्युदय महाकाव्ये प्रथमसर्गे स्मः वयं 77तमः श्लोकः अधुना पठिष्यते तत्र देवाः भगवन्तं स्वागतेः कारणं निवेदयन्ति किं निवेदयन्ति इत्यत्र उक्तम् एते क्षत्रियाः भूत्वा के ये पूर्वं भवता मारिता ते एव राजानः भूत्वा एतां पृथिवीं पीडयन्ति ये पूर्वं भवता मारिताः तेव इदानीं पुनः पृथिव्यां जन्म प्रलब्ध्वा राजानः भूत्वा भूमिं पीडयन्ति इति विषयः श्लोकं पठामि कृपया एकः अनम्यूट् कृत्वा अनुवदति चेत् सम्यक् अन्ये अपि अनुवदन्तु किन्तु म्यूट् मध्ये तैमे क्षत्रिया भूत्वा क्षोभयन्ति क्षमामिमाम् तव तेजसि यैर्नाथ धनुजैः शलभायितम् श्लोकः तैमे क्षत्रिया भूत्वा क्षोभयन्ति क्षमामिमां तव तेजसि यैर्नाथ धनुजैः शलभायितम् अस्य पदच्छेदः ते इमे तैमे इति तत्र ते तस्य एकारस्य ऐकारः ततः परं यवलोप संधिः अतः तैमे इति क्षत्रियाः भूत्वा क्षोभयन्ति क्षमाम् इमां तव तेजसि यैः नाथ धनुजैः शलभायितम्
अत्र संबोधनमस्ति हे नाथ, नाथ इति पदम्। ततः परं क्रियापदमस्ति क्षोभयन्ति। के क्षोभयन्ति, के पीडयन्ति? यैः दनुजैः शलभायितं ते। पूर्वं शलभः इव आचरितं तै ते। शलभ कीटः भवति किल, अग्नौ आगत्य पतति, तादृश। तव तेजसि, तव प्रतापे। दनुजैः कुत्र शलभायितं? तेजसि। कस्य तेजसि? तव। ते कां क्षोभयन्ति? यैः पूर्वं शलभायितं ते एव कां क्षोभयन्ति? क्षमां, पृथिवीं। कीदृशीं क्षमाम्? इमाम्, एतां। ते किं कृत्वा क्षमां क्षोभयन्ति? क्षत्रियाः भूत्वा। कीदृशाः क्षत्रियाः? इमे क्षत्रियाः। अन्वयः, हे नाथ, तव तेजसि यैः दनुजैः शलभायितं ते इमे क्षत्रियाः भूत्वा इमां क्षमां क्षोभयन्ति। प्रतिपदार्थं पश्यामः। हे नाथ, हे प्रभो, तव तेजसि, भवतः प्रतापाग्नौ, भवतः प्रतापे, यैः तनुजैः, यैः राक्षसैः, तन्नाम इदानीं यः कंसः सः पूर्वजन्मनि कालनेमि इति आसीत् किल, तथा एते। तथैव शिशुपालः अपि, तथैव अन्ये अपि राक्षसाः पुनः पुनः जाताः, विशिष्य त्रिवारं जाताः। शलभायितं, शलभवत् आचरितं, शलभाः इव दग्धाः। तव तेजसि पतित्वा ते दग्धाः। ते इमे, ते राक्षसाः, एते राक्षसाः क्षत्रियाः भूत्वा, पुनरपि भूमौ राजानः भूत्वा, इमां क्षमाम्, एतां पृथ्वीं क्षोभयन्ति, पीडयन्ति। अत्र वयं तात्पर्यं पश्यामः। अत्र उच्यते कविना यत् हे प्रभो, हे नाथ, ये राक्षसाः पूर्वं भवतः प्रतापाग्नौ शलभाः इव पतित्वा भस्मीभूताः, दग्धाः जाताः, ते एव सम्प्रति भूमौ पुनः लब्धजन्मानः राजानः भूत्वा एनां भूमिं व्यथयन्ति। पुरतः वर्तमानां भूमिं पीडयन्ति, व्यथयन्ति। सरलानि पदानि, एकः एव विशेषः अत्र अस्ति पदविवरणे। शलभायितं तन्नाम शलभवत् आचरितम्। एवं नाम धातु इति वदति किल, गरुडायते। उच्चैः यदि काकः उच्चैः आकाशे डयते चेत् किं काकः गरुडायते इति वदन्ति किल, तथा शलभवत् आचरितं शलभायितं, शलभवत् आचरति शलभायते इति। एवं केचन प्रत्ययाः भवन्ति, क्यङ् प्रत्ययः, एतादृश प्रत्ययाः अस्मिन् सन्दर्भे प्रयुज्यन्ते। पुनः द्वितीय क्रियापदमस्ति क्षोभयन्ति। क्षुभ सञ्चलने, क्षोभते, निच् प्रथमपुरुषः बहुवचनम्। अत्र निच् प्रयोगे क्षोभयन्ति, क्षुभ्नाति इत्यादि रूपाणि भवन्ति, अथवा क्षोभते इत्यपि भवति। अस्मिन् श्लोके अलङ्कारद्वयं
प्रयुज्यते। प्रथमं तु शलभः इव आचरितं शलभायितम् इति उपमा। तेजः प्रतापः एव अग्निः इति अत्र पश्यतु। यदि कविः वदति तेजाग्नौ शलभायितम् इति उच्यते चेत् रूपकं भवति, किन्तु अग्निः इति पदमेव न प्रयुक्तं, तद् निगलितं। यदा उपमेयम् उपमानेन निगलितं भवति तर्हि तत्र अतिशयोक्तिः भवति। अत्रापि अतिशयोक्तिः अस्ति। उभयोः उपमा अतिशयोक्त्योः संकरः अत्र अलङ्कारद्वयस्य। श्लोकं पठामः। तैमे क्षत्रिया भूत्वा क्षोभयन्ति क्षमामिमां तव तेजसियैर्नाथ धनुजैः शलभायितम्। अधुना 870तमं श्लोकं प्रति गच्छामः। पृथिव्याः वैशिष्ट्यम् अत्र उच्यते। निश्चयेन एषा पृथिवी पुरुषार्थानां प्रसवित्री एषा। कथं तद् इत्यपि उच्यते। सा इदानीं दैत्यभारात् दूयते, कष्टम् अनुभवति सा, अतः सा रक्षणीया हे नाथ इति देवैः निवेद्यते। श्लोकं पठामः। चतुर्णां पुरुषार्थानां प्रसवो यत्समाश्रयात् हव्यकव्यप्रसूरेषा धीर्यते दैत्यभारतः। चतुर्णां पुरुषार्थानां प्रसवो यत्समाश्रयात् हव्यकव्यप्रसूरेषा धीर्यते दैत्यभारतः। चतुर्णां पुरुषार्थानां प्रसवः यत्समाश्रयात् हव्यकव्यप्रसूः एषा धीर्यते दैत्यभारतः। अत्र प्रथमं तु एकं क्रियापदम् अध्याह्रियते भवति इति। कः भवति? प्रसवः भवति। केषां प्रसवः भवति? पुरुषार्थानां। चतुर्णां पुरुषार्थानां विशेषणं, संख्यावाचकं विशेषणं। पुरुषार्थानां प्रसवः कस्मात् हेतोः भवति? यत् समाश्रयात्, यस्याः भूमेः आश्रयात्। आश्रयणं स्वीक्रियते चेत् पुरुषार्थानां प्रसूतिः भवति, उत्पत्तिः भवति। धीर्यते, अत्र कर्मणि प्रयोगः। का धीर्यते? एषा। कीदृशी एषा? हव्यकव्यप्रसूः। कस्मात् कारणात् एषा धीर्यते? दैत्यभारात्। अन्वयवाक्यम् इत्थं भवति। चतुर्णां पुरुषार्थानां यत् समाश्रयात् प्रसवः भवति इति अध्याहर्तुं शक्नुमः। अत्र सा एषा हव्यकव्यप्रसूः दैत्यभारतः धीर्यते। अत्र प्रतिपदार्थं पश्यामः। चतुर्णां पुरुषार्थानां धर्म अर्थ काम मोक्षाः चत्वारः पुरुषार्थाः। अर्थः नाम अत्र प्रयोजनं, मनुष्यस्य जीवनस्य प्रयोजनं। चतुर्णामपि पुरुषार्थानां प्रसवः भवति। कस्मात् भवति? यत् समाश्रयात्, यस्याः आश्रयणेन
यस्याः भूदेव्याः आश्रयणात् चतुर्णां पुरुषार्थानां प्रसवः उत्पत्तिर्भवति एषा पुरोवर्तमाना भूमिः हव्यकव्यप्रसूः देवान्नस्य च पित्रन्नस्य च प्रसवित्री दोग्ध्री। हव्यं नाम देवान्नं, कव्यं नाम पित्रन्नं, पितॄणां कृते यद् तर्पणाय अर्प्यते तस्य नाम कव्यम् इति। हव्यं कव्यं च तद् पित्रन्नम् उच्यते। हव्यकव्यप्रसूः एषा पृथिवी इदानीं दैत्यभारात्, राक्षसानां भारात् दीर्यते, बाध्यते इति। अत्र तात्पर्यं पश्यामः। याम् आश्रित्य पुरुषार्थोत्पत्तिः भवति, या च देवार्थं पित्रर्थं च अन्नं प्रसूते, सा इयं पृथिवी अधुना राक्षसभारात् तोद्यते, पीड्यते, सर्वथा सर्वपुरुषार्थोपयोगिनी इयम् अवश्यं रक्षणीया इति भावः। सर्वपुरुषार्थप्राप्तौ एषा पृथिवी साहायिका भवति, साहाय्यम् आचरति, उपयोगिनी अस्ति। तद् कथम् इति पश्यामः। यत् समाश्रयात् चतुर्णां पुरुषार्थानां प्रसवः। तत्र प्रश्नः भवितुमर्हति, मोक्ष प्राप्तौ कथं पृथिवी उपयोगिनी इति। अन्यत् इतरेषां त्रयाणां तु वयम् अवगन्तुं शक्नुमः। भूमिम् आश्रित्य हि यज्ञादयः धर्माः सम्पादनीयाः। यत्किमपि धर्मकार्यं करणीयं तद् भूमिम् आश्रित्य एव। भूमिः प्रसूते चेदेव तानि वस्तूनि उपयुज्य यज्ञादि आचर्यते। धर्ममूलौ अर्थकामौ इह परत्र च, अस्मिन् लोके च अन्यलोकेषु च। मोक्षः अपि विद्याद्वारा धर्मसापेक्षः भवति। अत्र वेदस्य उपनिषदः, बृहदारण्यक उपनिषदः एका सूक्तिः उद्ध्रियते। अत्र व्याख्यातृभिः विविदिशन्ति यज्ञेन दानेन। तन्नाम वेत्तुमिच्छन्ति, ज्ञातुमिच्छन्ति। विदिशन्ति इत्युक्ते वेत्तुमिच्छन्ति, ज्ञातुमिच्छन्ति। मोक्षमार्गः कः इति ज्ञातुम् इच्छन्ति जिज्ञासवः मुमुक्षवः च। कथं तद् कुर्वन्ति इति चेत् यज्ञेन दानेन। यद्यपि ज्ञानान् मोक्षः इत्येव वेदाः वदन्ति, तथापि ज्ञानं प्राप्तुं चित्तशुद्धिः अपेक्षिता। चित्तशुद्ध्यै कर्माणि, नित्यनैमित्तिककर्माणि, पञ्चमहायज्ञाः च आचरणीयाः। तर्हि परोक्षतया वा तत्र द्रव्याणां पुनः अपेक्षा भवति। तेन कारणेन पुनः भूमेः साहाय्यं विना तद् कर्तुं न शक्यते। अतः एव चतुर्णां पुरुषार्थानाम् इति उक्तमत्र। अतः पुरुषार्थचतुष्टयस्य अपि क्षितेः आश्रयणेन, भूमेः आश्रयणेन एव उत्पत्तिः इति भावः। पुरुषार्थचतुष्टयमपि भूम्याः आश्रयणेन उत्पद्यते इति। पुनः हव्यकव्यप्रसूः इत्यस्य विषये पश्यामः। हव्यकव्ये देवपैत्रे अन्ने इति अमरकोशे उक्तम्। हूयन्ते प्रीण्यन्ते देवाः येन तद् हव्यम्, अथवा हूयते प्रक्षिप्यते, जुहोति इति वदामः किल, तस्यैव हूयते इति कर्मणि प्रयोगः। प्रक्षिप्यते, अग्नौ तथा प्रक्षिप्यते।
वा कूयते पितृभ्यः इति कव्यं भवति देवान्नं हव्यम् उच्यते पितृन्नं कव्यम् उच्यते अतः हव्यकव्यप्रसूः द्वयोः अपि प्रसवित्री एषा अत्र पदविवरणं द्रक्ष्यामः चतुर्णां चत्वारि इति प्रथमाविभक्तिप्रयोगः भवति तस्य प्रातिपदिकं चतुर् इति भवति अतः एव समस्तपदेषु प्रातिपदिकस्य प्रथमपदत्वेन प्रयोगः भवति चतुर्वेदः एवं चतुर्णां चतुर्शब्दः षष्ठीविभक्तिः नित्यबहुवचनं पुरुषार्थानां पुरुषाणाम् अर्थाः पुरुषार्थाः तेषां यत्समाश्रयात् यस्याः समाश्रयः यत्समाश्रयः तस्मात् हव्यकव्यप्रसूः हव्यं च कव्यं च हव्यकव्ये हव्यकव्ये प्रसूते इति हव्यकव्यप्रसूः दैत्यभारात् दितेः अपत्यानि पुमांसः दैत्याः दैत्यानां भारः दैत्यभारः तस्मात् दीर्यते इति क्रियापदं दृ इति धातुः दीर्घ ऋकारः भवति दृ कीर्यते कृ इत्येतेषां धातौ दीर्घ ऋकारः भवति दृविदारणे इति धातोः कर्मणि यक् प्रत्ययः प्रथमपुरुषः एकवचनम् विदारयति इति णिच् प्रयोगे भवति अत्र श्लोकं पठामः एकवारं चतुर्णां पुरुषार्थानां प्रसवो यत्समाश्रयात् हव्यकव्यप्रसूरेषा दीर्यते दैत्यभारतः अद्य अस्माभिः श्लोकद्वयम् अधीतम् अग्रिम प्रायः अग्रिमवर्गः अथ ततोपि वर्गद्वयं न भवति यतः अस्माकं कार्यक्रमाः सन्निहिताः अग्रिममङ्गलवासरे कश्चन विशेषकार्यक्रमः अस्ति कविसम्मेलनं ततः परं गीताशिबिरम् अनन्तरं परीक्षाणां सज्जता इत्यादीनि कार्याणि वर्तन्ते अतः कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शांति।